पूर्वपक्षद्वयोः एकैकं कृत्वा निराकरणं ये कथं जातम्। इदानीं द्वितीयः पूर्वपक्षः मीमांसा जीवपक्षः। जीवे अक्षरत्वासंभवात् जीवे अक्षरशब्दो जीवे न उपपन्नः जीवस्य जननमरणवत्वेपि न क्षरति स्वरूपेण न परिणमत इति स्वरूपाणि अन्यथा भावपरतया तथाक्षरशब्दस्य व्युत्पत्तिः अपि संभवति इति भावः। ननु तथापि परिणामी उपादानरूपं भूतयोनिं जीवस्य न संभवति अत आह स्वकर्म वशेन अयमाशय अगोत्रमवर्णमचक्षुरश्रोत्रमपाणिपादं यवनो गृहीतम् इति जीवे प्रसिद्धानां गोत्रादीनां निषीध्य जाति जातस्य अधिकरण विशेषाकांक्षायां तस्य एतस्यैव जीवस्य अधिकरणत्वोपपुक्तौ नाधिकरणान्तरम् अपेक्षणीयम्। तत्र बुद्धिगौरवापत्ति यत्र बुद्धि किमर्थं क्षपणीयं यदि तत्र जीवस्य अधिकरणत्वं नास्ति अधिकरणान्तरं जीवस्य अक्षरत्वबाधाय अन्यः कश्चित् अधिकरणम् अन्यम् अधिकरणं न अपेक्षते अतएव उपपद्यते च शरीरद्वारा गोत्रवर्णादिमतोऽपि जीवस्य साक्षात् सम्बन्धेन गोत्रादिमत्तया भ्रान्ति प्रतीतस्य रजदात्मना भ्रान्ति प्रतीतस्य रङ्गस्य रजत्वनिषेधं प्रति इव गोत्रादिनिषेधं प्रति अधिकरणत्वम्। क्यों जी भवि भट्ट जी स्पष्टं भवति न वा? नहीं स्वामी चरणा न भवति। नहीं स्वामी। अस्य कृते ये मन्त्रः यदि कण्ठस्थं किं नाम तथा अक्षरात् सम्भवति इह सौम्य सम्भवति इह विश्वम् यथोर्णनाभिः सृजते गृह्णते च तत्र ऊर्णनाभिदृष्टान्तेन जगतः उपादानत्वं तदुपादानत्वं तत्त्वस्य प्रधानस्य वा और जीवस्य वा प्रधानपक्षः निराकृतं तत्र अचेतनस्य प्रधानस्य अक्षरत्वं न भवितुमर्हति जीवस्यापि अक्षरत्वं न भवति अथैव तथाक्षरात् सम्भवति सौम्य अक्षरपदं कस्य कृते उक्तं परब्रह्मणः कृते परमेश्वर एव अक्षरपदेन निर्दिष्टः। दृष्टं च बाल्यकार्ष्यादिकरणस्य अवस्थाभेदेन तन्निषेधं प्रत्यधिकरणत्वम् एकस्मिन्नेव अधिकरणे बाल्यादिषु विजागृतादिषु तथा सर्वासु अवस्थासु व्यावृत्तासु अनुवर्तमानमहमित्येवं स्फुरन् सदा ये अहमहमिति स्फुरण सामान्यत्वेन बाल्यावस्थायामपि स्फुरति और पौगण्डकिशोरावस्थायामपि स्फुरति किशोर यौवनावस्थायामपि स्फुरति वार्धक्येऽपि कदानीमपि अहं न आसम् इति स्फुरणा न भवति अहं नास्मि इति कस्यापि स्फुरणा न भवति। तो एवं कार्श्यादि अवस्थासु अपि पुरा यहं पीवरः पुष्टकायः इदानीं केनचित् रोगादिभिः कार्श्यतां प्राप्तः अर्थात् क्षुतपरीतोऽस्मि पुनः स एव अहं किम् घृतप्राशनादिभिः इदानीम् अहं पुष्टकायः पीवरः सोऽपि अहमेव तत्र अधिकरणस्यैव अवस्थाभेदेन तन्निषेधं प्रत्यधिकरणं ननु अक्षरशब्देन जीवसाधारणेन ग्रहणप्रसक्तौ जीवे गोत्रसम्बन्धादि प्रतीतिकाले तत्र जीवस्यापि तदभावयोगप्रसक्तौ तद्विवच्छेदकत्वेन तस्य साफल्योपपत्तिः। तो अक्षरत्वं जीवस्य अगोत्रं ये गोत्रवर्णादीनाम् अभावः गोत्रादिमत्तया अपि भ्रान्ति प्रतीकं गोत्रादिमत्वा स एव जीवः कदाचित् किं गर्गगोत्रे उत्पन्नः कदाचित् गौतमगोत्रे उत्पन्नः कदाचित् शाण्डिल्यगोत्रे उत्पन्नः तो तस्यैव गोत्रम् इति गोत्रनिषेधं प्रत्यधिकरणं तस्य भवति वञ्जसैव भवति ननु अक्षरशब्देन जीवसाधारणेन तद्ग्रहणप्रसक्तौ तद्व्यावर्तनेन एव गोत्रम् इत्यादिकं सफलं स्यात् नान्यथा इति चेत् न
जीवे गोत्रसम्बन्धानि प्रतीति काले तदभावायोगप्रसक्तौ तद्व्यवच्छेदकत्वेनापि तस्य साफल्योपपत्तेः। उभयविधफलसम्भवेऽपि अयोगव्यवच्छेदस्यैव फलस्य ग्रहणं युक्तम्। इदानीम् उभयथापि वैफल्यं, तदानीं किं करणीयम्? अयोगव्यवच्छेदस्य फलस्य ग्रहणं युक्तम्। अयोग तत्र उभयतोऽपि फलस्य योगः न भवति इति व्यवच्छेदस्य फलस्य ग्रहणं करणीयम्। अधिकरणान्तरकल्पना लाघवात्। नो चेत् तत्र पुनः कस्यचित् अधिकरणान्तरं तत्र कल्पनीयं स्यात्। अयोगव्यवच्छेदफलस्य अगोत्रत्वादिरूपात् रूपोपात्तधर्मिगतत्वेन प्रत्यासन्नत्वात् च। अपरः हेतुः अयोगव्यवच्छेदफलः अस्य अगोत्रत्वादिरूपात् तद्धर्मिगतत्वे अगोत्रत्वं धर्मः, अगोत्रत्वं धर्मः और धर्मी जीवः, तो येषां तद्धर्मिगतत्वेन प्रत्यासन्नत्वात् च। अन्ययोगव्यवच्छेदस्य तु फलं ग्रहणं न युक्तम्। गोत्राद्यधिकरणव्यतिरेकेण तन्निषेधं प्रत्यधिकरणान्वेषण गौरवापत्तेः। अन्वययोगव्यवच्छेदस्य अगोत्रपदानुपातजीवगत अक्षरपदग्राह्यत्वयोगव्यवच्छेदात्मकत्वेन विप्रकृष्टत्वात् च। अन्वययोगव्यवच्छेदः तत्र गोत्रपदेन जीवस्य यस्य जीवस्य उपात्त अर्थात ग्रहणं न भवति तज्जीवगत अक्षरपद ग्राह्यत्वयोग विवच्छेदात्मकत्वम्। अर्थात अक्षरपदं जीवेन जीवगत अक्षरपदं तस्य ग्राह्यत्व योग्यता न भवति। ग्राह्यत्वयोगस्य योगत्व विवच्छेदात्मकत्वेन और विप्रकृष्टत्वात् च जीवः तत् अक्षरः न भवति। उपात्तधर्मिगते लभ्ये उपात्तधर्मिगतफले लभ्ये न अनुपात्तधर्मिगतं फलं ग्राह्यम्। अतएव अननविधेः उपात्तौ अवहननगत अप्राप्ताशय परिपूर्ण रूपः तदयोगव्यवच्छेद एव फलं, न तु अनुपात्त नखविदलन निवृत्ति रूप तदयोगव्यवच्छेद इति नियमस्य परिसंख्यातो भेद इष्यते। यतो हि उपात्त धर्मिगते फले लभ्ये अनुपात्त धर्मिगत फलं ग्राह्यं भवति, ग्राह्यं न भवति, न अनुपात्त धर्मिगतं फलं ग्राह्यम्। अतएव आहनन विधेरुपात्तम्। व्रीहीन् अवहन व्रीह्यादीनाम् अवहनन विधेः उपात्तौ अवहननगत अप्राप्तांश परिपूर्ण रूप तदा अयोग व्यवच्छेद एव फलं, न तु अनुपात्त नखविदल निवृत्ति रूप। तस्य अवहनन प्राप्तांश परिपूर्णम् एव तस्य विवच्छेदः तस्य फलं भवति, और यत् नखविदलनादिभिः अनुपात्त तस्य निवृत्तिर् न भवति। तदा अयोग व्यवच्छेद इति नियमस्य परिसंख्यातो भेद इष्यते। तस्मात् अगोत्रत्वादि विशेषणं जीव इव न ब्रह्मणि स्वारस्येन अन्वेति प्रधाने तु अचेतने गोत्रादि प्रसक्त्यभावात्। अचेतने प्रधाने गोत्रं न भवति, तत्र गोत्रादि प्रवर्तनं न भवति। अतएव तत्र तु नास्त्येव नाम अक्षरत्वम्, और यत्तद् अदृश्यं गोत्र यत्तद् अदृश्यम् अग्राह्यम् अगोत्रम्, ये अस्मिन् अस्य मन्त्रस्य अत्र मीमांसा चलति। यत्तद् दृश्य अगोत्रम अवर्णम चक्षु अश्रोत्रम अप्राणिपादम्। अगोत्रम चक्षु अव्रणम अपाणिपादम्। तत्र गोत्रादि अधिकरण व्यतिरेकेण तन्निषेधं प्रत्यधिकरणान्वेषण गौरवापत्ति न अनुपात्त धर्मिगतं फलं ग्राह्यम् अस्यापि जातम्। अवहननादिषु तत्र अवहननादिभिः यत्र किं भवति यथा नखविदलनादीनां निपत्ति यथा न भवति, एवमेव गोत्रत्वादि विशेषणं जीव इव
न ब्रह्मणि स्वारस्येन अन्वेति प्रधाने तु अचेतने गोत्रादि प्रसक्ति अभावात् नान्वेति इति स्पष्टमेव ननु यथैव अगोत्रत्वादिकं जीव एव सुरसतो अन्वेति न ब्रह्मणि प्रधाने वा एवं अदृश्यत्वम् अग्राह्यत्वं यत्तददृश्यम् अग्राह्य इत्यादि अस्य मन्त्रे यद् अदृश्यत्वम् अग्राह्यत्वं यत् प्रोक्तं हृदय बाह्य प्रपञ्चवृत्तौ प्रपञ्चभिन्ने दर्शनादिप्रसक्तम् इति च प्रधान एव अन्वेति न तु जीवे ब्रह्मणि वा ततश्योपक्रमगत अहृदयत्व अग्राह्यत्व अनुसारेण अगोत्रत्वादिकं प्रधाने नेतुं युक्तम् इति चेत् न उपक्रमगतादि लिङ्गद्वयादौ उपरितनानाम् अनेकलिङ्गानां प्रबलतया तदनुसारेणैव दृश्यत्व अग्राह्यत्वयोः नैतम्यत्वात् एवं च अगोत्रत्वादि अनुसारेण रामसलायि महाभागाः सन्ति किम् ना ये कोई पढ़न संपदा नारायण अद्य तु भवतां इस संपदा निर्गतः बहिरेव निर्गतः नैने संपदा इदानीं किं भवति तत् न किञ्चरति बहु तत् व्यापृतिः अतः किञ्चित् विलम्बेन आगच्छामः तदेव संपदा अच्छा अच्छा यः भवतां दर्शनं नाभूत् जी संपदा तपश्च तत्र सत्य भवन्ति रामचन्द्र महाभागाः अपि तत्र भवन्ति संपदा ते तैः पृक्तं तत्र व्यापृता अस्मि यदि तत्र किमपि आवश्यकम् आपतितं चेत् तत्र नास्ति बहु आवश्यकं पश्चात् जी संपदा जी अस्य कृते बहु प्रौढेषु एव अस्य विचारः भवितुम् जी संपदा ततश्च अक्षरात् परतः परात् जीवात् परः परमेश्वरः इति तत्र अमूर्तत्वप्रमाणत्वम् अमनस्त्वं च निषेधस्य प्रतियोग्यधिकरण अनधिकरणत्व लाघवमयोः लाघवम् अयोगव्यवच्छेदफललाभ लाघवम् अव्यवच्छेदफललाभलाघवं च अनादृत्य परमेश्वर एव चेतनत्वेन प्रसक्तस्य मूर्तिमत्वादेः व्यावर्तनार्थम् इति योजने न चाक्षरात् परतः परोऽपि जीव इत्येव पूर्वपक्षोऽस्तु तत्र जीवः अक्षरात् परतः परः इति परतः परोऽपि जीव इत्येव पूर्वपक्षोऽस्तु इति अक्षरशब्दस्य प्रधानपरत्वोपपत्तेः इति न शङ्कनीयम् तथा सति ब्रह्मश्रुति अपरा अत्र प्रतिपत्तिः उपस्थापिता अक्षरात् परतः परः तत्र जीवः अक्षरात् परतः पर जीव एव भवति इति पूर्वपक्षः यदि वर्तते तत्र अक्षरशब्दस्य प्रधानपरत्व उपपत्तिः प्रधाने एव अक्षरपदं प्रधाने रूढिः भवति न भवति इति न शङ्कनीय यदि प्रधाने अक्षरशब्दः रूढिः तर्हि तथा सति ब्रह्मश्रुति लिङ्गसामान्य समाख्यानाम् अनवकाशत्वापत्तेः अतः परमेश्वर एव अक्षरम् इति ब्रह्मश्रुतिलिङ्गसमाख्यानाम् अनवकाशत्वापत्ते यदि अक्षरशब्दः प्रधानपरत्वम् अक्षरशब्दस्य प्रधानपरत्वम् इति स्यात् चेत् तर्हि श्रुतिलिङ्गसमाख्यानां तत्र अवकाशः न भविष्यति अर्थात् षडलिङ्गरीत्या अस्य तात्पर्यनिश्चये तत्र किं बाधा समायास्यते अक्षरं प्रधानं जीवो वा इति पूर्वपक्षस्य प्रवृत्तत्वात् दृश्यत्वादिगुणक इति सौत्रं धर्मधर्मनिर्देशम् अनुरुध्य अक्षरम् इति धर्मनिर्देशः कृतः यः सर्वज्ञः सर्वविद् यस्य ज्ञानमयं तपः अस्य कृते बॉबी भट्ट जी जी स्वामी चरण यदि उपनिषद मंत्राः नोपस्थिताः तस्य अस्य अर्थः सम्यक् ऊहितुं न शक्यते जी
अयमाशयः यत्पादस्य यदपदस्य प्रकृताक्षरपरामर्शित्वात् सर्वज्ञत्वं सर्ववित्वं सृष्टव्यालोचनरूपज्ञानवत्वं च प्रकृतस्य अक्षरस्य एव धर्मः। यः सर्वज्ञः सर्ववित् यस्य ज्ञानमयं तपः अत्र यत् इति यः सर्वज्ञः यः यः इति पदस्य यत्पदस्य सर्वज्ञत्व सर्ववित्वम् इत्यादीनां प्रकृतस्य अक्षरस्यैव धर्मः न तु प्रधानस्य जीव प्रधानस्य जडत्वात् तन्न भविष्यन् सर्वज्ञत्वादीनां तु तत्र प्रत्युत विरोधः एव भवति और जीवस्यापि सर्वज्ञत्वं न भवति। कथम् अल्पज्ञः अणोः संसारी कर्ता भोक्ता सुखी दुखी एवं विधा जीवः अक्षरः भवितुं न शक्नोति। न तु प्रगरिष्यमाणस्य अक्षरात् परतरस्य। यदि भवता ये पुरा एका अत्र वादिना प्रत्याक्षिप्तं यत् अक्षरात् परतः परः जीवः भवति तर्हि जीवस्यैव धर्माः सर्वधर्माः सेत्स्यन्ति। अक्षरत्वादिधर्माः जीवस्यैव कथं न स्युः। न तु प्रगरिष्यमाणस्य अक्षरात् परस्य सर्वनाम्नः प्रकृतत्व संभवे प्रगरिष्यमाण परत्व कल्पना अनौचित्यात्। मुण्डके प्रथमखण्डे यः सर्वज्ञ इति मन्त्रः। तत्रैव खण्डे भूतयोनिः प्राक्कृतः अक्षरात् परस्य तु तृतीयखण्डे प्रस्तावः। ये पुरा यत् प्रोक्तं ब्रह्म श्रुति लिंग समाख्यानम् अनवकाशापत्ते तत् ब्रह्म श्रुतिलिंग श्रुतिषडलिङ्गानाम् तत्र अनवकाशः स्यात् येभ्यः तात्पर्यनिश्चयः विधातुं न शक्ष्यति कोऽपि। अत एव प्रधानपरत्वम् अक्षरशब्दस्य दूरादेव निरस्तम्। अक्षरात् परस्य तु तृतीयखण्डे प्रस्ताय इति सन्निहितपरामर्शसम्भवे अत्यन्तव्यवहितपरामर्शना औचित्यात् च। न च प्रकृतपरत्वे तपसा चीयते ब्रह्म इति अव्यवहितपूर्वमन्त्रप्रकृतपरत्वं एव स्यात्। अत्र तपः शब्द ये भवता एव प्रोक्तं तपः शब्दः क्वचित् आलोचनार्थं कस्मिंश्चित् गणे किं प्रसिद्धं वा? न स्वान्तरु न मास्ति। तप आक्रोश इत्यादि तप ऐश्वर्ये जी। आलोचनायां सम्पदः नास्ति। मैं तद्दिनं यस्य ज्ञानमयं तपः अत्र किञ्चित् यथा तपः इत्यनेन तत्र तप इत्यनेन कृच्छ्रचान्दरायणादीन् व्यावृत्य भगवता गीतासु प्रोक्तम्। देवद्विजगुरुप्राज्ञ पूजनं शौचमार्जवं ब्रह्मचर्यमहिंसा च शारीरं तप उच्यते। तो एतेषां देवद्विजगुरुप्राज्ञ पूजनादीनां तत्र क्वापि तप इति शब्देन तप इति शब्दस्य अर्थतः अर्थगत्या एवं संगतिः न लगति। जी सम्प्रदाय जी एवमेव महत्प्रसादसौन्नित्वादीनामपि तपः इति शब्देन ग्रहणं न भवति। तो ये किं नैरुक्तिको अर्थः यद्वा ईदृशा अर्थाः शब्दशास्त्रे किं मन्यन्ते? जी सम्प्रदाय यः सर्वज्ञः तत्र तपसा चीयते ब्रह्म इत्यत्र मंत्रः तन्मन्त्रोक्त तपःशब्दविवरणार्थं यः सर्वज्ञ इति मंत्राणाम् आकांक्षाक्रमेण अवतरणम् उपपद्यते। ये भागवती प्रसंगः आगच्छति तपः स तपोतप्यत तपस्तप्त्वा ये उपनिषत्सु वर्तते। भागवते ब्रह्मणः अपि तपः एताकार बकार इत्यनयोः अक्षरद्वयं भगवतः तत्र अव्यक्तात् परतरे भगवान् तकार पकारयोः उपदेशं कृतवान्। तेन तत्तु ज्ञानमय एव तपः ज्ञानमयं तपः आसीत्।
न च तथाक्षरात् तस्माद् इति अपादानपञ्चमीनाम् अर्थैक्यरूप्यप्रकृति रूपी अकृत अप्रत्यभिज्ञानविषयत्वात् प्रबलम् इति तदनुसारेण सो बिभ्यत् कस्मान् बिभेमीति द्वितीयाद्वै भयं भवति। एवं बृहदारण्यकवचो की बृहदारण्यकवचो की सतपः सतपो सतपो तप अतप सतपः तपस्तप्त्वा एवं ब्रह्मणः अपि यः तपः कृतं सर्वादौ तद् ज्ञानात्मकम् एव आसीत्। यस्य ज्ञानमयं तप इति उक्त्या तत्र तु कृष्णचान्द्रायणादीनां तदानीं तु प्रसङ्गः एव नास्ति। हिरण्यगर्भस्य हिरण्यगर्भेण यादृशः तपः तपश्चीर्णं तत्तु ज्ञानमय एव आसीत्। तपसा चीयते ब्रह्म। अत्र चीयते इत्यस्मिन् चयनार्थक धातुः वर्तते, उपचीयते एव। जी जी तथा जी धातु चीते इति संग्रहः वर्तते। तथा हि प्रथमदृष्टान्तेन तावदूर्णनाभिः स्वशरीरैकदेशभूत एकराभूतया लालया तन्तुमिव परमेश्वरः स्वशक्तिशकलेन प्रपञ्चं सृजति। किन्तु तत्र किञ्चित् सादृश्यं वर्तते। तत्र अभिन्ननिमित्तोपादानत्वेन ऊर्णनाभेः लाला इत्यस्य ऊर्णनाभिः यदि निमित्तोपादानम् ऊर्णनाभिः लाला इति भवितुं शक्नोति। लालया तन्तुमिव परमेश्वरः स्वशक्तिशकलेन प्रपञ्चं सृजति संहरति च इति लक्ष्यते। तो तथा सति ऊर्णनाभिवियोगेन तल्लाला सृष्टतन्तोरिव परमेश्वर पृथग्भावेनापि प्रपञ्चस्य कदाचित् अवस्थितिं स्यादिति शङ्कायां द्वितीयदृष्टान्तः। द्वितीयदृष्टान्तः किं भवति? विश्वलिङ्गदृष्टान्तः। जी स्वामी। तेन औषधीनां पृथक् पृथक् पृथिवी अपृथक् सिद्ध्या पृथिव्यैकदेशत्ववत् प्रपञ्चस्य परमेश्वर अपृथगभावसिद्ध्या तदेकदेशत्वम् इति तस्य सर्वोपादानत्वं लभ्यते। तर्हि यथा पुरुषस्य स्वशरीरैकदेशे हस्तपादादिर्यत्नेन परिपालनीयाः तस्मिन् कदाचित् उपहन्यमाने तदुपादानसृजीवतः पुरुषस्य दुःखित्वं तथा च परमेश्वरस्य स्वशरीरभूतशक्तिैकदेशः प्रपञ्चो अवश्यं परिपालनीयः। तस्मिन् कदाचित् उपहन्यमाने दुःखं दुःखित्वं स्यादिति शङ्कायां तृतीयः दृष्टान्तः। ऊर्णनाभिः तृतीयः आसीत्, द्वितीयः तथा पावकात् सम्भवति विश्वं। तृतीयदृष्टान्तः कस्य आसीत्? द्वितीयस्तु आसीत् पावकात् विश्वलिङ्गः, तपसा चीयते ब्रह्म। द्वितीयः तपसा चीयते ब्रह्म इति तु दृष्टान्त एव न वर्तते। संभवतीह विश्वम् तथा क्षरात् संभवतीह विश्वम् इति तृतीयः दृष्टान्तः आसीत्। परमेश्वरस्य ये तेन औषधीनां पृथिव्य पृथक् सिद्ध्या पृथिव्यैकदेशत्वप्रतिपन्ना स्वशरीरैकदेशो हस्तपादादियत्नेन परिपालनीयः। तस्मिन् कदाचित् उपहन्यमाने यदा ये मृत्तिकाम् कुलालः मृत्तिकाम् उपमर्दयन् घटादीन् निर्माति। तत्र घटादि निर्माणे चक्रचालन और चक्रचालनादि तत्र पुरुषस्य दुःखित्वं परमेश्वरे प्रसज्येत। तो तत् व्यावर्धनाय तृतीयदृष्टान्तः तेन यथा जीवतः पुरुषात् उद्भूते तत्शरीरैक देशे केशनखादौ तेन परिपाल्यमाने कदाचित् उपमन्यमानेऽपि पुरुषस्य दुःख अस्पर्शः तथा प्रपञ्चे परमेश्वरादुद्भूते तेन परिपाल्यमाने कदाचित् उपहन्यमानेऽपि न तस्य दुःखस्पर्श इति परमेश्वरस्य प्रपञ्चपालयितृत्वं प्रपञ्चप्रयुक्तदोषास्पृष्टत्वं च लभ्यते।
एतत् सिद्धम् अभिन्ननिमित्तोपादानत्वादिकं प्रपञ्चयितुमेव तपसा चीयते ब्रह्म इत्यादि मन्त्रैः तस्य सृष्टव्य आलोचनादिकं प्रपञ्चते न चैवं भूतम् अभिन्ननिमित्तोपादानत्वरूपं भूतयोनित्वम् अचेतनस्य प्रधानस्य असर्वज्ञस्य जीवस्य च उपपद्यते एवं च अगोत्रमवर्णम् इत्यादि अमूर्तत्वात् प्राणत्वादिवत् ब्रह्मण्येव चेतनत्व सामान्य प्रसक्त जीवधर्म व्यावर्तकतया योजनीयम् एवमेव यथा अत्र प्रधाने जीवस्य वा अक्षरत्वं व्यावर्तितं प्रथमेन दृष्टान्तेन तृतीयेन वा दृष्टान्तेन त्रिभिः दृष्टान्तैः यथा ब्रह्मणः प्रधानस्य वा किम् अक्षरत्वं व्यावर्तितं तथैव चैतनत्वसामान्यप्रसक्तजीवधर्मव्यावर्तकत्वम् अपि एवमेव ऊहनीयम् यथा सुदीप्तात् इति मन्त्रे स्वरूपग्रहणम् अपि जीवरूपकार्याभिप्रायेण योजनीयम् न तु एतस्मात् जायते प्राणो मनः सर्वेन्द्रियाणि च इति अनन्तरं मन्त्रे वक्ष्यमाण प्राण मनः प्रभृति अचेतन कार्य अभिप्रायेण योजनीयम् इति सूत्रे अदृश्यत्वादि गुणकः यत्तत् अदेश्यमग्राह्यम् अवर्णम् इत्यादि श्रुतेः तद्गुणक इति पुल्लिंग निर्देशो भूतयोन्यभिप्राय इति प्रागेव उक्तम् पुल्लिंग निर्देशः अत्र यत्तत् अदृश्यमग्राह्यं यत् और तत् इति पदेन पुल्लिंग निर्देशः भवति इति पूर्वमेव उक्तम् यद्यपि विषयवाक्ये तत्र ब्रह्म इति पदे नपुंसकं भवितव्यम् और परमेश्वर इति पदे परमेश्वर अभिप्रायेण पुल्लिंगम् इति प्रयोगः यद्यपि विषयवाक्ये यथा यया तदक्षरम् इति अक्षरशब्दस्य यया तदक्षरम् अथ परायया तदक्षरमधिगम्यते इति शब्दस्य प्रथमनिर्दिष्टत्वात् लघुत्वात् च तेनेव सूत्रेऽपि धर्मनिर्देशः कर्तुम् उचितः तथापि धर्मोक्तिरित्यनेन गृहीत अत्र धर्मी अक्षरे धर्मिनिर्देशः वर्तते धर्मनिर्देशः वर्तते धर्मिनिर्देशः अत्र नास्ति इति उपरि पूर्वम् अस्माभिः मीमांसितं विचारितम् विशेषणीभूत अदृश्यत्वादि गुणमुखेन प्रकृताक्षररूपो भूतयोनिः धर्मित्वेन निर्दिष्टा ननु एवं सति लाघवाद् भूतयोनिरित्येव धर्मनिर्देशः कर्तुम् उचितम् अत्र धर्मनिर्देशः मा भूत् अक्षरत्व धर्मनिर्देशः क्रियेत धर्मनिर्देशः अत्र समीचीनम् इति चेत् सत्यम् अधिकरणवैफल्यशङ्का परिहारार्थम् इदं धर्मनिर्देशः कृतः यदि धर्मनिर्देशः क्रियेत चेत् न यदि लाघवात् भूतयोनिः इति अक्षरस्य धर्मनिर्देशः कृतः भूतस्य भूतानां भूतप्रपञ्चस्य कारणत्वम् इति धर्मः अस्य इति धर्मी तो धर्मनिर्देशः इति क्रियेत तर्हि शोभनं स्यात् तो धर्मनिर्देशे कृते सतिपि कापि बाधा नास्ति किन्तु किं भविष्यति अधिकरणस्य वैफल्यं भविष्यति अधिकरणं किम् अधिकरणं भवति अदृश्यत्वादिकरणम् अदृश्यत्वं यत्तद् अदृश्यम् अग्राह्यमचक्षुः अग्राह्यम् इत्यादि अग्राह्य तस्य अधिकरणस्य तत्र वैयर्थ्यं स्यात् यदि क्वचित् धर्मनिर्देशः स्यात् क्वचित् धर्मनिर्देशः स्यात् चेत् तो अधिकरणस्य वैफल्यम् एव तावत् स्यात् अधर्मवैफल्यं धिया अधिकरणवैफल्य भीत्या अस्माभिः धर्मनिर्देशः न क्रियते तेन अदृश्यत्वादि परमेश्वर गुणो भवितुम् अर्हत्येव अदृश्यम् अग्राह्यम् इत्यादि श्रवणात् पृथिव्यादि नियामकेन शरीरेण पृथिव्यादिषु इदानीं पूर्वं यथा अन्तर्यामि ब्राह्मणे अन्तर्यामि अधिकरणे अस्माभिः यदधितं
पृथिव्यादिनियामकेन शरीरेण पृथिव्यादिषु परमेश्वरस्य दृश्यत्वं स्पृश्यत्वम् अत्र स्पृश्यत्वम् आदि इति पदेन वायोः स्पृश्यत्वम् एवं ऊहनीयम् आकाशस्य श्रोतव्यत्वम् और वायोः स्पृश्यत्वम् अग्नेः दृश्यत्वम् और जलस्य रसयितव्यं रस्यत्वम् और पृथिव्याः घ्रियत्वम् तो एवं परमेश्वरस्य दृश्यत्वं स्पृश्यत्वं च प्रसज्येत इति शङ्कावारणार्थमेव तो यत्तद् अदृश्य दृश्यत्वं वारणार्थमेव खलु अदृश्यमग्राह्यम् इत्युच्यते रूपस्पर्शहीने स्वरूपे दर्शनाय प्रसक्त्याभावेन तत्र अदृश्यत्व अग्राह्यत्वयोः अव्यक्तत्वात् समझे मौली व्हाट इज जी स्वामी चरण। अशब्दमस्पर्शम रूप नित्यमगंधवच्च यत् इति कठश्रुतिः दर्शनादिप्रसक्त्य भावेन तादृश्यत्वग्राह्यत्वयोः अव्यक्तव्यत्वात् श्रुतोपपत्त्यर्थम् श्रुतोपपत्य पुरा श्रुतोपनिषद श्रुतो श्रुतोपपत्त्यर्थं पृथिव्यादिनियामक शरीरस्य अस्मदादि दर्शनादि अयोग्यत्वादि कल्पनीयम् अपाणिपादादि श्रवणम् अपि दर्शनादि योग्य पाणिपादादि अभावाभिप्रायम् इति उपपत्तिः सूचिता भवति ननु अधिकरणान्तेषु सूत्रे पादसंगति सूचनार्थं विशेषणं नास्ति किमर्थम् अस्मिन् अधिकरणे तत्कृतम् उच्यते पूर्वपक्षे स्पष्टानां ब्रह्मश्रुतिलिङ्गवाक्यानाम् अक्षरात् परे अन्वयो अभिमतः तेन स्पष्टब्रह्मलिङ्गवाक्यचिन्तनार्थे तृतीयपाद एव अस्याधिकरणस्य संगतिः न द्वितीयपादः प्रथमे तु स्पष्टलिङ्गवाक्यविचारः द्वितीये अस्पष्टब्रह्मलिङ्गवाक्यविचारः तृतीये पादे स्पष्टास्पष्टब्रह्मलिङ्गवाक्यचिन्तनार्थं तृतीयपादस्य अधिकरणस्य संगतिः द्वितीयपादे संगतिः नास्ति इति शङ्का भवति तन्निराकरणाय द्वितीयपादे अपि अस्य संगति सूचनार्थं द्वितीयपादे अस्पष्टलिङ्गविचारः भवति स्यादेतत् द्वितीय संगति उपपादिता अर्थात न तेन उभयत्र संगतम् अपि एतदधिकरणम् उभयत्र द्वितीयपादेपि सुसंगतं तत्र स्पष्टास्पष्टलिङ्गविचार पक्षेपि अस्य सम्यक् संगतिः भवति और अस्पष्टलिङ्गेपि सम्यक् संगतिर्भवति उभयत्र संगतम् अपि एतदधिकरणम् उभयत्र न प्रवर्तनीयम् उभयत्र यद्यपि उभयत्र संगतम् यद्यपि अदृश्याधिकरणम् उभयत्र संगतम् अदृश्यं तत्र अस्पष्टलिङ्गत्वम् अपि वर्तते अस्पष्टास्पष्टलिङ्गत्वम् अपि वर्तते यद्यपि द्वितीयाध्यायेपि और तृतीयपादेपि यथावत् सुसंगतम् तथापि सप्तमाधिकरणे न प्रवर्तनीयम् उभयत्र न प्रवर्तनीयम् इति एकत्र प्रवर्तनीयम् इति सति प्रथमादिक्रमे कारणाभावात् अत्रैव प्रवर्तितम् प्रथमातिक्रमणे द्वितीये तत्र कारणाभावात् प्रथमस्य अतिकरणे कारणं नास्ति अतैव अत्रैव द्वितीये ये प्रवर्तितम् इति संगति उत्पादिता भवति तत् पूर्वपक्ष एतावता पूर्वपक्ष स्यादेतत् अर्थात् तन्न यथा सुदीप्तात् इति मन्त्रोक्तमक्षरं पावकाद् विस्फुलिङ्गात् तावद् भूतयोन्यक्षरम् इति सम्प्रतिपन्नम् अतः तदनन्तरमन्त्रे ब्रह्मगतपरत्वावधितया अस्य स्पष्टास्पष्टलिङ्ग वाक्यचिन्तनार्थे
सति अपि द्वितीये पादे यस्य समावेशस्य अधिकरणस्य समावेशः केवलतं कृतम् इत्यस्य अत्र इति पूर्वपक्षः आसीत् स्यादेतत् नाम तन्न तत्र अतः तदनन्तरम् अनन्तरमन्त्रे ब्रह्मगतपरत्वावधिया निर्दिष्टम् अक्षरम् अपि तदेव इति एतत् प्रत्याख्येयम् ब्रह्म अस्य अनन्तरं ब्रह्मगतपरत्वावधि यः अक्षरं निर्दिष्टं तथाक्षरात् सम्भवति यः विश्वं तत्र निर्दिष्टम् अक्षरम् अपि तदेव इति एतद् प्रत्याख्येयम् अस्य प्रत्याख्यानम् अस्य निराकरणं स्यात् तथा च भूतयोनि अक्षरस्य ब्रह्मपरत्वसिद्धौ तत्प्रधानं जीवौ वा इति अङ्गीकर्तव्यम् इति तथैव तदनुसारेण यथोर्णनाभिः इत्यादिकं प्रधाने जीवे वा यथा कथञ्चित् योजनीयम् इति आशङ्कानिराकरणार्थं तस्य प्रधानजीवत्वपक्षयोः अनुपत्यनन्तर प्रदर्शनपरत्वेन उभयत्र उत्तरसूत्रम् अवतारयति पुनरिति ಈ ಪುನರಿತಿ ಸೂತ್ರಂ ಸ್ವವಿಚಾರಯಿಷ್ಯಾಮ ವಿಶೇಷಣ ಭೇದ ವ್ಯುಪದೇಶಾತ್ ನೇತರೌ ವಿಶೇಷಣ ಭೇದ ವಿಪದೇಶಾತ್ ನೇತರೌ ವಿಶೇಷಣ ಭೇದ ವ್ಯುಪದೇಶಾಭ್ಯಾಂ जीवप्रधानयोः अनुपपत्तिं पुनः अत्र अस्मिन् विशेषण भेद व्यपदेशाभ्यां नेतरौ इतरौ अर्थात् नेतरौ अनयुक्त ये उभयोः कमपि नास्ति न इतरौ जीवप्रधानयोः अनुपपत्तिं वाह विशेषण भेद व्यपदेशाभ्यां नेतरौ अस्य विचारः श्वः भविष्यति ये चिरधन चंद्रिका उद्घाट्यते बॉबी भट्टमावागा जी स्वामी चरण पौर्णमासी शशधर इव यः प्रस्फुरन् निस्तरङ्गं चिद्व्योमस्फारनादो रुचिविसरलसद्बिन्दुवक्त्रोन्मिमालम् आद्यस्पन्दस्वरूपी प्रथयति सकृदोङ्कारशुण्डः क्रियादृक् दन्त्यास्योऽयं हठाद्वः स शमयतु दुरितं शक्तिजन्मा गणेशः रामसलाईमावागा पत्रीगुप्त परिभाषणे तकारे रेफः रीकारः भवति रकारः वा भवति नहीं रेफा मंत्री मंत्री गुप्त परिभाषा में संभव तिरी मकारः त्र यथा प्रये तकारः रेफा संपदा दुभयम् इकारः रीकारः नास्ति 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 पदः तथा नुम् भवति तथा मन्त्रेति मन्त्रेति मन्त्री मन्त्रताम् अजसि तत्त्वमं वसा गुप्तभाषितजगदविजृम्भणा मन्त्रतां भजसि तत्त्वमं वसा गुप्तभाषितं मन्त्रं जगदविजृम्भणा अत्र गुप्तभाषितमन्त्रं भवति अहमर्थः अहमर्थम् आदिमान्त्यविहीनास्ते मन्त्रास्यु शरदब्रवत् अकार मकार विहीना सर्वेपि मंत्रा अर्थात अहमर्थ अपर्यवसेया मंत्राः शरदब्रवत् मोघाः भवन्ति गुप्तभाषितम् अहमर्थ एव गुप्तभाषितम् यतोहि जगदविजृम्भणा अकार अकार मकार त्रिभीतमात्रकाक्षराणां तत्तत्तत्त्वसन्दर्भात् शाब्दी आर्थी च सृष्टिः आर्थी शाब्दी च सृष्टिः जगद्रूपिणी विजृम्भते तो जगद विजृम्भणा भवत्याः गुप्त भाषितं यद् भवति तत् मंत्रतां भजसि अर्थान्तरूहे तत्र विज्ञानाकल प्रलयाकल और मंत्र मंत्र मंत्रेश्वराः मंत्रमहेश्वराः इति क्रमेण शुद्धाद्वये एतेषां स्थितिर्भवति मंत्रतां भजसि तत्त्वमप्पसा त्वम् एव मंत्रतां भजसि त्वं मंत्रात्मिका मंत्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षी त्वं मंत्रतां भजसि द्वितीयं पठ्यतां जी पंडित जी अक्षिमात्र विशरत् शिखं शिवे अक्षिमात्र विसरक्षिकं शिवे
वह्निमुग्रमुदरे वितन्वती वह्निमुग्रमुदरे वितन्वती ग्रस्तकालतनुभानुमत्कला ग्रस्तकालतनुभानुमत्कला उदये दिशसि शक्तिजृम्भणम् ओदये दिशि शक्तिजिम्भणम् यदानीं उदयः अर्थात कुंडलिनी रूपिणी भगवती कालसंकर्षणी अम्बा यदानीं उदयति उदयति उत उपरि गच्छति और शक्तिजृम्भणं शक्तेः जृम्भणं भवति ज्ञानेच्छा क्रिया चित्परा शक्त्याकारेण यदानीं इत्यादि आकारान् बिभर्ति तदानीं किं भवति सर्वादौ वह्निमुग्रमुदरे वितन्वति अक्षमात्र विसरत् सशिकं सशिकं वह्निः अक्षमात्र विसरत् तत्र नेत्रे प्रसरन्ति अर्चित् भयस्य तं पत्नीमग्निम् ये तत्र अक्षि इत्यादिषु अर्चिः शिखा अक्षमात्रे नेत्रे विसरन्ति शिखा अर्चिः सा भवति अग्नि अग्निं विसरत शिखं विभो शिखा शिखी वह्निः वह्निमुग्रमुदरे वितन्वति उदरे मूलम् आरभ्य नाभिपर्यन्तं वह्निकुण्डली रूपेण वितन्वति स्वात्मानं प्रसारयति ग्रस्तकालतनुभानुमत्कला यदानीं तदनन्तरं सा च पुनः भानुमत्कला भानोः द्वादशकला अनातादि सम्बन्धी तत्र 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 प्रविलीयते सा च द्वादशकला पुनः स्वोदये चंद्र भानुमत कला स्वोदये स्व चंद्रमसः चंद्रमा सूर्य तेजसा ये प्रकाशत तत्र चंद्रमा स्वोदये भगवत्याः उदय स्वोदये यत्र ग्रन्थस्य विधानम् एव वर्तते किं चिद्गगनचन्द्रिका चिद्गगनचन्द्रिकायाः उदये सति शक्तेः विजृम्भणं भवति तो एवं अत्र येषां मते न तत्र सूर्यो भाति अत्र अनुकृतिः अनुकृते वादरायणं चित् शक्तिः रूपेणैव एतेषां वह्नि सूर्य और अग्नि चंद्रमा एतेषां प्रकाशकत्वं भगवत्या एव आपात्ता भवति तमेव भान्तमनुभाति सर्वं यस्य भाषायाः अनुकारः भवति तस्य भाषा सर्वमिदं विभाति अथ इदानीं सकलप्रमाता अस्मदादि सदृशः साधकः शाश्वतानन्दविश्रामभूमौ लयाय प्रार्थ्यमानः शक्तिमातरमस्तौ ये सकलप्रमातृत्वं भवति साधकस्य शून्यप्रमातृत्वं विहाय यदानीं उद्यमः अन्तः परिस्पन्दे शुद्धविद्यातत्त्वे यदानीम् अवतिष्ठति ततः अनन्तरं ये उद्यमः बहिरङ्गप्रसरतया शून्यप्रमातृत्वं तत्र पञ्चकञ्चुकानां कञ्चुकिता आसन् तत्र प्रगता तत्र पुरुषप्रकृति इत्यादि पृथिवीयन्तम् एतेषाम् अस्य शून्यप्रमातृत्वम् एव मन्यते ततः उपरि तु स्वप्रयत्नेन तत् कर्तुं न शक्यते न हि इच्छानोदनं तस्य किं वर्तते न हि इच्छानोदनं तस्य उपायत्वेन वर्तते न हि इच्छानोदनं तस्य तत्र उपायत्वेन वर्तते किन्तु आत्मबलस्पर्शात् पुरुषः तत्समः भवति आत्मबलस्य स्पर्शः भवति शुद्धविद्यायां तदानीं ये आत्मविद्यायाः स्पर्शः आत्मबलस्य स्पर्शः आत्मबलस्य आत्मबललाभे विश्वं स्वात्मसात् करोति तो आत्मसात् करणाय बलस्य लाभाय भगवत्याः प्रार्थना क्रियते महाकविना तत्र ते सदसदर्थशून्यता तत्र ते सद असद तत्र निर्वृतिर्जयति यत्र विश्रमः निर्वृत्तिर्जयति यत्र विभ्रमः मातृतत्करणगोचरोचिता मातृतत्कर्णगोचरोज्झिता कालमनुतल्लयोस्तु मे काल्यकालमनुतल्लयोस्तु मे तत्र काल्यकालः कलशब्दसङ्ख्यानयोः काल्य इति काल्यकालः भवति यस्मिन् काल्यः कालो जगत् तस्मात् अनपेतः काल्यः
काल्यः इति कालातीतः यत् अकालः तत्र मे लयः स्यात्। तत्र ते सदसदर्थ तत्र नाम उपर्युक्ते यत्र यस्मिन् एतेषां चिल्लयः भवति चिदात्मनि यत्र साधकः जीवशिवभावं विसृज्य भगवत्या ऐक्यं प्राप्नोति तत्र सद् असदर्थशून्यता सदर्थ अपि तत्र न गति असदर्थ अपि न भवति सदर्थ अर्थयोः शून्यता अनादिमत् परब्रह्म न सदन्नासदुच्यते सर्वतः पाणिपादः तत्सर्वतोक्षिशिरोमुखं पादं तत्सर्वतोक्षिशिरोमुखं मुखः सर्वतः श्रुतिमल्लोके सर्वमावृत्य तिष्ठति। एवं सदर्थ असदर्थ अर्थात भावातीतः यत्र तव यत् पदं भवति निर्वृतिर्जयति यत्र विश्रमः तत्र एकान्ततः विश्रमः भवति श्रमः आयासः तत्र नामतोऽपि न व्याप्तत्वात् तत्र गद्यादीनां तर्ह्येव सम्भवः यदि कस्मिंश्चित् देशे न्यूनता क्वचित् अतिरेकः वा स्यात् क्वचित् वैषम्यं स्यात् तर्ह्येव गतिर्भवति यदि समत्वेन शान्तः समत्वेन सदा पूर्णत्वं भवति तो तत्र भवति विश्रान्तः निस्तरङ्गत्वं भवति विश्रामः आत्मविश्रान्तिः और विश्रमः किं भवति आनन्दपर्यायः चमत्कृतिः विश्रान्तिः और आनन्दः तत्सर्वम् एतेषां पर्यायाः एव तन्त्रशास्त्रे प्रसिद्धाः। मात्रे तद्कर्णगोचरोचिताः मात्री अर्थात माता कर्णगोचरोचिता कर्णानां विषयेन्द्रियाणां यत्र गोचरः विषयेन्द्रियाणां तत्र संयोगेन यद् मातृत्वं भवति तच्च तत्र परित्यज्यते। शब्दादिविषयाणाम् एतेषां विषयाणां ग्रहणहेतूनाम् इन्द्रियाणां तदनन्तरम् अन्तःकरणसंयोगादिभिः अहं जानामि घटं जानामि अयं घटः इति प्रतीतेः आधारत्वं यत् प्रमातृत्वं भवति तच्च तत्र न भवति। प्रमितिप्रमाणव्यवहारयोः आश्रयत्वम् आश्रयभूतः प्रमाता अपि तत्र उच्यतम् अर्थात् विसृज्यते। तत्र किं भवति काल्यकालमनु तत्र काल्यः काल कालपरिच्छेदः तर्हि एव पुरा प्रोक्तं कालकर्षिणी कालात् उन्मनीय अवस्थातः अकालं समनीय अवस्थातः जीवम् अणुं तत्र उन्मन्य अवस्थायां कर्षयति आकृष्य तत्र स्थापयति अतैव भगवत्याः कालकर्षिणी इति नाम। काल्यकालमनुतल्लयोस्तु मे तस्मिन् दशायां मम लयः अस्तु अत्र लयः क्वचित् व्युत्थानाय लयः न तच्चिराय मे लयः अस्ति इति सकृदेव अकाले कालाकालमकालकं ये तत्र द्विविधा तत्र त्रिस्रः कोट्यः सन्ति कालः अकालः कालाकालः तो काल्य हे काली अत्र सम्बुध्यन्तम् एकाली भगवती एवं अकालं मनु तल्लयोस्तु मे मात्रकर्ण गोचर उच्चिता यावस्था यत्र विश्रमः निवृत्तिर्भवति यत् सदसदयोः यत्र उभयोः एकमुष्टम् एव युगपत्रेव प्रहाणं भवति उभयो यत्र गतिर्भवति तस्मिन् स्वविश्रान्ति आत्मविश्रान्ति दशायां मम लयः स्यात्। लयः समावेशः लयः नाम आगमिकाः तत्र लय चित्तलयः इति न इच्छन्ति लयः नाम समावेशः मय्येव मन आगत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः तत्र निवसिष्यसि नाम चिराय निवसिष्यसि ततः व्युत्थानं न भवति। व्युत्थानदशायाम् अपि तत्र शिवसद्भावः कस्य न क्रियते व्युत्थितस्य तस्य कारणानि त्रयोदश करणानि कर्ण सर्वजायमानो जगदश्चैतन्यप्रयोगचतुरः तस्य करणानि त्रयोदश तेषां त्रयोदश करणं स्पष्टं भवति न वा भवति इंद्रियाणि पंचकर्मेन्द्रियाणि मनोबुद्धि अहंकारः चित्तम् आगमशास्त्रे अंतःकरणे न गण्यते प्रकृतिरेव अंतःकरणं प्रकृतिरेव चित्तम् इति केषाञ्चित् ये कः आसीत्
राजानक आनंद इत्यादीनां षट्त्रिंशत्तत्त्वसन्दोह इति ग्रन्थस्य प्रणेतुः मते चित्तम् एव प्रकृतिरेव चित्तं भवति। तो एवं करणानि त्रयोदश तेषां गोचरा विषयाः तैरुचिता रहिता प्रवात्रेन्द्रियविषयक्षमता बहिरुक्ताः। तर्हि एव उपरि कुण्डलिन्याः उन्मेषः प्रोक्तः। कुण्डलिन्याः इदानीम् उन्मेषः, इदानीं कुण्डलिनी उन्मिषति, अग्निकुण्डली, सूर्यकुण्डलिनी, चन्द्रकुण्डलिनी इति रूपेण प्रवात्रप्रमाणप्रमेय इत्यादीन् आत्मसात् कृत्वा स्वमहिम्नि स्वसंविदाकारतया यदानीम् अवतिष्ठति तदानीं भवति विश्रान्तिः। तस्मिन् दशायाम् इन्द्रियविषयक्षमता सर्वापि तत्र इन्द्रियेभ्यः किमपि तदानीं भवति यत् किमासीत् तत्र यत्तद् अदृश्यमग्राह्यम् अचक्षुः सन्तश्च असन्तश्च सदसद् शून्यं, सदसद् सद्भावः अपि नास्ति असद्भावः अपि नास्ति। तो तादृशं यद् आनन्दं, यत् शून्यता रिक्तता भवति, प्रपञ्चोत्तीर्णत्वव्यपेक्षया शून्यता भवति। तत्र बौद्धादिषु इव असद्भाव प्रपञ्च निस्वभावत्व रूपशून्यता तत्र नास्ति। एवं भूता निर्वृत्तिः सुखम् आनन्दो जयति सर्वोतकर्षेण वर्धते। अतः ससंज्ञो यत्र ते इते इति युष्मत्सम्बन्धेन पराम्बा एव अत्र निर्दिश्यते। चिच्चक्रेश्वर्याः विश्रमः, ये चित्चक्रेश्वरी भवति तदा स्वसंविद चक्रेश्वर्या स्वसंवित् किं भवति, ये अन्तिमं सूत्रं वर्तते पृथ्वीविज्ञानोदयस्य प्रकाशानंद तदानीं स्वसंवित चक्रेश्वरत्व प्राप्तिर्भवति, स्वसंवित चक्रेश्वरत्वं भवति। स्वसंवित चक्रम् एव चित्चक्रम्। चिच्चक्रेश्वर्याः तस्याः चक्रेश्वर्यत्वं चक्रैश्वर्यं प्राप्यते। तत्र चित्चक्रेश्वर्याः विश्रमः स्वरूपेण अवस्थानतया केवलं चिदानन्दयोः प्राचुर्यानुभवः। एतादृशो निकेतः पुरुषार्थतया सर्वेषां स्पृहणीयः। तो ये ग्रन्थादिभ्यः न ज्ञायते। सर्वो जनः किं भवति, अनुकूल प्रतिकूल विषये सर्वो जनः रामसराई महाभागाः निसर्गतः एव व्युत्पन्नः। जी जी स्थान पढ़ना जी संतना पशवः पशुभिश्चाविशेषात् जी जी स्थान पढ़ा हमारे पूर्णपाणिम् उपलभ्य गावः आगच्छन्ति, दण्डोत्यत पाणिम् आगत्य भीत्या पलायन्ते पशवः गवालयः। एवं ये तत्र हानोपादान विवेकः सर्वेषां निसर्गतः भवति। अत एव प्रोक्तं कश्चित् कस्मिंश्चित् विश्वं ललितोपासितु। सर्वोऽपि जनः जात एव सर्वानर्थनिवृत्ति परमानंद प्राप्ति इत्यस्मिन् दीक्षितः जायते। अत्र उक्तं चित्चक्र एतादृशो निकेतः पुरुषार्थतया सर्वेषां स्पृहणीयः। सर्वाशापहान्या सर्वपाशापहान्या विश्वमाया निवृत्त्या च चिदानंद इच्छा ज्ञान क्रिया शक्ति सामरस्यास्पदत्वात् कालो जगदभक्षकः प्रसिद्धः तस्माद् अनपेतः काल्यः। मम विच्छेदस्तु एवं काली इति सम्बुध्यन्तम् और अग्रे अकारम्। अनेन काल काली काल्य इति अस्मिन् इति निश्चय ण्यत्वा प्रत्ययः काल्य। काल्य इसमें कश्चित् ये पदं शुद्धम् अशुद्धं वा काल्य इति पदम् काल्य इति संपद काल्य तु समीचीनं काल्य इति काल्यं यत् प्रत्ययः कृतम् अनेन अनपेतार्थे बाहुलकाद् यत्। जी स्थान पर कालादनपेदं काल्यं कालाद् अनपेतः काल्यः, अनपेतार्थे बाहुलकाद् यत्। प्रसिद्धिजगदभक्षकः कालाद् अभिन्नः प्रारब्धकर्मभोगानन्तरं देहपादानन्तरं सर्वेषाम् अनुग्राहकः काल्यो यः कालस्तमनुपश्चात् तत्पूर्वोक्तस्पृहणीयतायाः कारणात् प्रार्थये तत्र मे साधकजीवस्य लयो लीनतां जीवनावसानप्राप्तिः। अर्थात् तत्र मे विश्रमः स्यात्। विश्रान्तिः स्वरूपावस्थितिरेव तत्र विश्रान्तिः। अस्तु भवतु पैश्यायां लोट्।
माद्रे ततकरणगोचरोच्चिता सदसदर्थशून्यता रूपा निर्वृत्तिर्जयतु अलक्षणमचिन्त्यमभ्युपदेश्यम् एकात्मप्रत्ययसारं प्रपञ्चोपशमं शान्तं शिवम् अद्वैतं यच्चतुर्थं मन्यते तदेदानीं शिवस्य क्रमत्वपक्ष अपेक्षयैव शक्तेरक्रमत्वम् इति प्रतिपादयन् पञ्चधा प्रसूतं कलनशब्दार्थं निरूपयन् कालस्यापि कलयित्रीं काली शक्तिं स्तौति तो कालं कालस्यापि या कलयित्री कालम् अपि या जनयति तादृशीं शक्ति कालाग्निरुद्रः लयमेति यस्या एक अन्तिमः क्रमस्तोत्रे वर्तते नक्तं महाभूतलये श्मशाने नक्तं महाभूतलये श्मशाने दिक्खेजरी चक्रगणेन साकम् ఈ కాలం మహాకాలం అపి కాలం మహాకాలబలం గ్రసంతి భగవతి కాలం మహాకాలం ఆకృష్ణేన తత్ర అలంగ్రాస అలంగ్రసంతి ఇది భవతి చరవణానంతరం కాలం మహాకాలమలం గ్రసంతి కలన శబ్దార్థం నిరూపయన్ కాలస్యాపి కలయితిరీం కాళీ శక్తిం స్తౌతి క్షేపమం వితనోతి సంఖ్యయా क्षेपमम्बवितनोति संख्यया తద్గ్రహశ్చ సహసా అపరత్రయే तद्ग्रहश्च सहसा परत्रये అక్రమః సఖలు కాల ఈశ్వరే अक्रमः स खलु काल ईश्वरे यमुष्य भवति स कालियसौ प्रत्यमुष्य भवति च काल्यसौ ఈ కాళీకి పదం ఆగమరహస్య గ్రహీ అస్య పదస్య ఆగమరహస్య గృహీతం అర్థం प्रतिपादयन् महाकविना भगवती अत्र अस्मिन् श्लोके स्तुता क्षेपमं वितनोति संख्यया क्षेत तत्र अक्रमः परा क्रमः क्रमाक्रमः इत्यादि उत्तीर्णः तत् यद्यपि अत्र वर्तते क्षेपे कलगतौ कलसंख्याने कलशब्दे इति कलशब्दस्य काल काली शब्दयोर अर्थावगमाय कलन पदार्थावगमः संख्यया क्षेपं विदनोति तद्ग्रहश्च परत्रये सहसा तद्ग्रहं करोति अक्रमः स खलु काल ईश्वरे अक्रमत्वात् प्रत्यमुष्य भवति काल्यसौ अत्र काली इति पदस्य बहुविधा व्याख्याः सन्ति श्वः विचारयिष्यामः ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्मा परमार्थाववासिने नम्यन्ते स्वामिने इनके से